हरिः ॐ गणानां गणपतिं हवामहे प्रियाणां प्रियपतिं हवामहे निधीनां निधिपतिं हवामहे वसु मम आहमजानि गर्वधमा त्वमजासि गर्वधम्। ॐ नमो भगवते गजाननाय। संसारमोहनगणेशकवचम् विष्णुर्वाच। संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दस्य बृहति देवो लम्बोदरः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम्। 32 मन्त्रो ललाटं मे सदा वतु। ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनम्। तालुकं पातु विघ्नेशः सन्ततं धरणीतले। ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम्। ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम। दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः। ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदा वतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदा वतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदा वतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदा वतु। ॐ क्लीं ह्रीमिति कंकालं पातु वक्षाय स्थलं च गम्। करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत्। प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः। दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः। पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः। कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च। ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः। अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः। स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः। इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम्। संसारमोहनं नाम कवचं परमाद्भुतम्। श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले। वृन्दावने विनीताय मह्यं दिनकरात्मज। मया दत्तं च तुभ्यं च यस्मै कस्मै न दास्यसि। परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च विधिवत्। कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः। अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम्। इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। विष्णुर्वाच। संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दस्य बृहति देवो लम्बोदरः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम्। 32 मन्त्रो ललाटं मे सदा वतु। ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनम्। तालुकं पातु विघ्नेशः सन्ततं धरणीतले। ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम्। ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम। दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः। ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदा वतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदा वतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदा वतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदा वतु। ॐ क्लीं ह्रीमिति कंकालं पातु वक्षाय स्थलं च गम्। करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत्। प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः। दक्षिणे पातु विघ्नेशो
नैऋत्यान्गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं च तुभ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कंकालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यान्गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं च तुभ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु
विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कङ्कालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नटेत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कङ्कालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु
सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यान्गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदा वतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नाशिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदा वतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदा वतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदा वतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदा वतु ॐ क्लीं ह्रीमिति कङ्कालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यान्गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य
कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कंकालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नटेत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति कथितं वत्स सर्वमन्त्रौघविग्रहम् संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कंकालं
कङ्कालं पातु वक्षाय स्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदा वतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नाशिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदा वतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदा वतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदा वतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदा वतु ॐ क्लीं ह्रीमिति कङ्कालं पातु वक्षाय स्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य
कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कंकालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः विष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं क्लीं श्रीं गमिवै सततं पातु लोचनं तालुकं पातु विघ्नेशः सन्ततं धरणीतले ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम् ॐ गं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्ताश्रतालुकां जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति कंकालं
पातु वक्षाय स्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले वृन्दावने विनीताय मह्यं दिनकरात्मज मया दत्तं चतुर्भ्यं च यस्मै कस्मै न दास्यसि परं परं सर्वपूज्यं सर्वसङ्कटतारणं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचास्यास्य कलां नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः।